तामवोभिः शन्न इन्द्रावरुणराताभ्या समिन्द्रा सोमा सविताय संयो शन्न इन्द्रा पूषणा वायुसातो स्वाहा ॐ सन्नः भगः समुनः कंसहस्तो सन्नः वृन्धि कंसन्तुरायः सन्नः सत्यस्य सुयमस्य कंसः सन्न अर्यमा पुरुजात अस्तु स्वाहा ॐ तन्नो धाता समुदत्तानस्तु तन्नो गुरुते भवतो सदाभिः तन्नो रोदसी बृहति तन्न अद्रिः तन्नो देवानां शोभानि सन्तु स्वाहा ॐ तन्नो अग्नि ज्योतिरनीको अस्तु तन्नो मित्रा वरुणावस्विनाशं तन्नः सुकृतानि सन्तु तन्नः ईशीर अविभातवातः स्वाहा ॐ तन्नो द्यावा पृथिवी पूर्वभूतं समन्तरिक्षं दशयेन अस्तु तन्नो औषधिर्बलिनो भवन्तु तन्नो रसस्तिरस्तु जिष्णुः स्वाहा ॐ तन्नो इन्द्रो वसुर्भिदेवो अस्तु समादित्येभिः वरुणः सुशंसः तन्नः रुद्रो रुद्रेभिजालसः सन्नस्तप्राज्ञाभिरीह शृणोतु स्वाहा ॐ सन्नः सोमः भवतु ब्रह्म सन्नो ग्रावाण समसन्तु यज्ञः सन्नः वरुणाग्निदयो भवन्तु सन्नः प्रस्वा संवस्तु वेदिः स्वाहा ॐ सन्नः सूर्य पुरचक्षा उदेतु सन्नस्तस्रं प्रेषो भवन्तु सन्नः पर्वता ध्रुवयो भवन्तु सन्नः सिन्धवः संसन्तापः स्वाहा ॐ सन्नं अदितिर्भवतु पृथिभिः सन्नं भवन्तु मृदा तर्कः सन्नः विश्वं समपूषाणस्तु सन्नं भवित्रं संवस्तु वायुः स्वाहा ॐ सन्नो देवः सविता भद्रायमाणः सन्नः भवतु स्वस्तं विभातिः सन्नं पर्जन्यं भवतु मृदाभ्यः सन्नः क्षेत्रस्य पतिरस्तु शम्भुः स्वाहा ॐ सन्नं देवा विश्वदेवा भवन्तु सरस्वती साधिभिरस्तु समभिषाचः सम्भ्रातिशाचः सन्नं दिव्याः पार्थिवाः सन्नं अप्याः स्वाहा ॐ सन्नं सत्यस्य पतयो भवन्तु सन्नं अध्वन्तः समसन्तु गावः सन्नं ऋभवः सुकृतः सुहस्ताः सन्नं भवतु पितर हवेषु स्वाहा ॐ सन्नं अज एकपात् देवो अस्तु सन्न अहिर्वृद्धिः समुद्रः सन्नं नवादपेरुरस्तु सन्नः प्रतिर्भवतु देवगोपाः स्वाहा ॐ इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे चतुष्पदे स्वाहा ॐ सन्नं वातः पवतां सन्नस्तपति सूर्यः सन्नं तनिक्रदेवः पर्जन्य अविवर्षतु स्वाहा ॐ महानि संभवन्तु नः संरात्रिः प्रधीयतां सन्न इन्द्राग्नि गौतामोभिः सन्न इन्द्रावरुणाराताभ्या सन्नं इन्द्रापूषणवाजसातो समिन्द्रा सोमा सविताय संयोः स्वाहा ॐ सन्नं देवीरभीष्टयो आपो भवन्तु पीतये संयो रविश्रवन्तु नः स्वाहा ॐ शान्त्यन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिः औषधयः शान्तिः वनस्पतयः शान्तिः विश्वदेवाः शान्तिर्भवतु सर्वं शान्तिः शान्तिरेव शान्तिः श्यामां शान्तिरेधि स्वाहा ॐ तच्चक्षुर्देवहितं पुरस्ताविक्रमुच्चर पश्येम सदा सतं जीवेम सदा सतं श्रूयाम सदा सतं प्रभवाम सदा सतमदिनाः श्याम सदा सतं भूयश्च सदा सदा स्वाहा ॐ यज्जाग्रतौ दूरमुदैति दैवं तदुत्कृष्टस्य तथैव ते दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा ॐ येन कर्मण्यपदस्मनिषेण यज्ञे कृण्वन्तु विरधेषु धीराः
यदपुर्गं यक्षमन्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ॐ यत्प्रज्ञानमुतचेतकृतिश्च यज्ञरतिरन्तं मृतं प्रजासु यस्मान्नं हृदे किञ्चन क्रमक्रियते तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ॐ येनेदं भूतं भुवनं भविष्यत् परिपूरितममृतेन सर्वं येन यज्ञस्ताय सप्तो होता तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ॐ तस्मिन् रुजः सामं यदस्ति यस्मिन् प्रतिष्ठिता रथा नाभाविवादा यस्मिन् चित्तं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ॐ सुधारते रस्वानीव यन्मनुष्यानि नीयते अभिजीविर्वाजिनैव हृत्प्रतिष्ठं गजनिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ॐ नमः भवस्वतन्तो नमः भवस्व संगमे संजनाय समर्पते संराजन्न सौरेभ्यः स्वाहा। ॐ अभयं न करन्तं तर्किं अभयं यावापृथिवीभुवे अभयं न पश्चादभयं पुरस्तादुत्तरादभयं न अस्तु स्वाहा। ॐ अभयं मित्रादभयं ज्ञातादभयं ॐ अभयं मित्रादभयं अमित्रादभयं ज्ञातादभयं परख्या अभयं नक्तमभयं दिवानहं सर्वा आशा मम मित्रं भवन्तु स्वाहा। इति ईश्वर